डबल कूल। मूकं करोति वाचालं पंगुं लंघयति गिरिं यत् कृपा तमहं वन्दे परमानंद माधवम्। नमो नमः प्रियांसः दर्शकाः। प्रिय दर्शकाः, पुनरागताः वयं वार्तावल्याः नवाङ्कमादाय भवतां समक्षम्। अहमस्मि नीतीश भारद्वाजः। स्वीयाभिवन्दनं प्रकटयामि भवद्भ्यः सर्वेभ्यः। अहं लता अपि अत्र भवतः सर्वान् दर्शकान् प्रति प्रणतिततिं निवेदयामि। प्रिय वीक्षकाः, अद्यत्वे वृक्षेषु पुरातनपत्राणि पतन्ति, लतासु सुन्दराणि विविधानि कुसुमानि पुनः शोभयितुं प्रकृतिः उद्यता अस्ति। प्रकृतेः सुन्दरतां वीक्ष्य पक्षिणां मधुकलरवः चित्ते आनन्दं जनयति। सत्यं वदति। तावत् अद्यतनं कार्यक्रममपि तथैव चित्ताकर्षकेण मधुरस्वरभूषितेन सुभाषितेन एव समारभामहे। नयस्य विनयो मूलम् विनयः शास्त्रनिश्चयात् विनयस्येन्द्रियजयः तद्युक्तः शास्त्रमृच्छति। नीति का मूल विनय है और शास्त्र में निश्चय होने से विनय की प्राप्ति होती है। इसी तरह विनय का मूल इंद्रिय जय है और इंद्रिय जय की प्राप्ति तो शास्त्र ज्ञान ही प्राप्त कराता है। The root of morality is humility, and humility is achieved by having faith in the scriptures. Similarly, the root of humility is victory over the senses, and only the knowledge of scriptures helps in attaining triumph over the senses. शोभनं सुभाषितम्। एतादृशैः सुभाषितैः स्वीये जीवने अस्माभिः अपि नित्यं हि नवता आनेतव्या। दर्शकाः आगच्छन्तु, इदानीम् अग्रे सरामः प्रवाहि वार्ता प्रस्तुति प्रभागे जागतिकान् घटनाक्रमान् च प्रस्तुमः। प्रधानमन्त्री नरेन्द्र मोदी देशवासिनः प्रति पत्रं विलिख्य विकसित भारतस्य निर्माणार्थं जनानां परामर्शान् समर्थनं च अभियाचितवान्। सः उक्तवान् यत् भवतां जीवने समायातं स्वीकारात्मकं परिवर्तनं हि गतानां 10 वर्षाणाम् अस्माकं महती उपलब्धिः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी जनसम्पर्काभियानस्य अन्तर्गतं दक्षिणभारतस्य केरल, तेलंगाना, तमिलनाडु राज्येषु प्रचाराभियानं समारब्धवान्। एतस्मिन् क्रमे प्रधानमन्त्री तेलंगाना, कर्णाटक राज्ययोः जनसभाः सम्बोधितवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मु हैदराबादे स्थिते कान्हा शान्तिवनम् इत्यत्र विश्वाध्यात्मिक महोत्सवे सम्मिल्य संस्कृति मन्त्रालयेन अथ हार्टफुलनेस इति संस्थाद्वारा आयोजिते 4 दिवसीयाध्यात्मिकता शिखर सम्मेलने सहभागितां समाचरितवती। 5 दिवसार्थं भारतयात्रायाम् आगतः भूटान देशस्य प्रधानमन्त्री शेरिंग टोब्गे इत्येषः राष्ट्रपतिपदासीनां द्रौपदी मुर्मु वर्यां मिलितवान्। नेतृद्वयमध्ये महत्वपूर्णेषु विषयेषु चर्चा समाचरिता। ततः परं भूटान प्रधानमन्त्री राजघाट स्थले महात्मा गान्धी वर्यस्य समाधिस्थले श्रद्धासुमनांसि अपि अर्पितवान्। पेट्रोल डीजल इति शिलातैलभेदयोः रूप्यकद्वयस्य अपचितेः पश्चात् उपभोक्तृषु महान् मोदः दृष्टिङ्गतः। परिवर्तितानि नवमूल्यानि प्रवर्तितानि जातानि। राजस्थान प्रशासनेन तावत् इतोपि मूल्यप्रवर्धितकरे प्रतिशतद्वयस्य अपचितिः कृता अस्ति। मॉरिशस देशस्य पोर्ट लुइस इति स्थले भारतीय नौसेनायाः पोते सुजाता इत्यत्र एकं विशेष योगसत्रम् आयोजितं गतम्। एतस्मिन् सत्रे भारतीय नौसेनायाः अथ मॉरिशस नेशनल कोस्ट गार्ड इत्येतस्य राष्ट्रिय तटरक्षक विभागस्य प्रायः 50 कर्मिणः सहभागितां समाचरितवन्तः।
अन्ताराष्ट्रिय क्रिकेट् परिषदः प्रत्यग्रनिकष सम्बद्धे मानाङ्कने भारतीय कन्दुकक्षेपकः आर् अश्विन् इत्येषः जगतः शीर्ष कन्दुकक्षेपकः अस्ति संवृत्तः। अपरत्र वेल्लकानां मानाङ्कने भारतीय दलनायकः रोहित शर्मा षष्ठे स्थाने राजते। संस्कृतं नाम दैवी वाक्। दर्शकाः, अद्य वयं किमपि अद्भुतं विशिष्टं हि स्वीकृत्य आनीतवन्तः। अपि जानाति, सद्य एव जयपुरे अखिल भारतीय रूपक महोत्सवः आचरितं गतः। दर्शकाः, अद्यतनं वृत्तं तं रूपक महोत्सवम् आधृत्य एव निर्मितमस्ति। दर्शकैः सह वयमपि पश्यामः रूपक महोत्सव विशिष्टं हि वृत्तविशेषम् एतत्। काव्यं दृश्यं श्रव्यं च इति द्विविधम्। अथ यत्र च श्रवणं दर्शनम् इति सम्भवति द्वयमपि तदुच्यते दृश्यम् इति। एतस्यैव नटैः अभिनयकारणात् अभिनेयं नटादौ पात्रगतस्वरूपारोपात् च रूपकम् इति पदेन अपि भवति व्यवहारः। समग्रतः रूपकं नाट्यम् अभिनेयं नाटकम् इत्येभिः नामभिः यत् सहृदय हृदयैः गीयते तदेव उच्यते सामान्यतः रूपकम् इति। मनुष्या नाशं यान्तु प्रबुद्धा निखिल रिपुगणा। तावत् अचिरमेव आयोजितं गतस्य विशिष्टस्य 20 अखिल भारतीय रूपक महोत्सवस्य किमासीत् अस्ति च स्वरूपम् इति प्रथमतः उदीयात् प्रश्नः। यदि वसन्तोत्सवस्य नाम्ना प्रसिद्धोऽयम् उत्सवः कौमुदी महोत्सव नाम्ना परिवर्तितम् अभवत्। अनन्तरं नाट्योत्सव रूपेण अस्य आयोजनं भवति स्म। सम्प्रति केन्द्रीय विश्वविद्यालय स्तरं प्राप्य पुनः एतस्य अभिधानं यत् वर्तते अधुना नाट्य महोत्सवः इति उच्यते। वस्तुतः विशिष्टानां रूपकाणां विशिष्टाभिनय कौशल्य पुरस्सरं प्रतिफलं जातं प्रदर्शनं चतुर्दिवसीये 20 अखिल भारतीय रूपक महोत्सवे जयपुर परिसरे। अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य परिसरान् परित्यज्य विहाय अतिरिच्य आदर्श महाविद्यालयाः 3, विश्वविद्यालयाः अन्ये 3 एवं 6 संस्थाभ्यः छात्राः रूपकाणि प्रदर्शितवन्तः। तानि रूपकाणि सर्वाण्यपि प्रतियोगिता दृष्ट्यापि उत्तमानि आसन्, मनोरञ्जकानि आसन्। तावत् विविध रूपकाणां प्रस्तुतिक्रमे बहुत्र वीरताख्यापनं दृष्टम्। तस्य संकटस्य प्राणा संकटे पतिष्यन्ति। काल भैरवान् कंपया ममापि खड्ग कश्चन ज्ञानम्। सहैव करुणारसः अपि सहृदयैः कुशीलवैः अनुभावितः। तथा वक्तुं समर्थः सद्मः। यदि मम प्राणोऽपि अपेक्षितः तर्हि आख्यातु। अपरत्र धर्मगतं भ्रष्टाचारं प्रति प्रहरणम् अपि अत्र रूपक प्रदर्शनक्रमे दरीदृष्टम्। ओम ह्रीं क्रीं आइस्क्रीम हे देवा। अथ प्रतिपदम् इव एव कुशलाभिनय पुरस्सरं प्रहसनं तु सर्वैः अनुभूतमेव। लगने गुरुं स्थापय। सुंदरी
अथ प्रहसनं समेत्य सामाजिकविषयान् आधुनिकान् स्वीकृत्य अपि रूपकप्रदर्शनम् अत्र विशेषतः सिद्धं चित्ताकर्षकम्। अत्र प्रभावोत्पादकं सङ्गीतसमायोजनं तु उपस्थितान् भाषेतरप्रयोक्तॄन् दर्शकान् अपि संस्कृतप्रियान् एव कारितवत् इति केन ननु नानुभूतं स्यात्। वस्तुतः रूपकमहोत्सवस्य एतस्य वैशिष्ट्यं तु संस्कृतभाषां समेत्य आधुनिकभाषाणां यथावसरं सुप्रयोगः अपि अभिलक्षितः जातः। अखिल भारतीय रूपक महोत्सवस्य उद्देश्यं वर्तते भारतीयतायाः, भारतीय संस्कृतेः, भारतीय भाषाणां च प्रसारः प्रसारश्च। एवं अखिल भारतीय रूपक महोत्सवस्य चरमं लक्ष्यं वर्तते शिक्षणं भारतीयतायाः, भारतीय संस्कृतेश्च प्रचारः प्रसारश्च, स्वात्माभिमानस्य सृष्टिश्च। नूनम् अखिल भारतीय स्तरीयाः रूपकमहोत्सवाः ईदृशाः युगानुरूपत्वं स्वस्मिन् समाविशन्तः, भाषाणां क्रमे संस्कृतं सन्ततं सारयन्तः च भाषा संस्कृतिपरं गौरवम् अपि सम्पोषयन्तः सदैव वैशिष्ट्यं भजेरन् इति तु ध्रुवम्। नारायणदत्तमिश्र विहितं वृत्तं, वार्तावली टीटी न्यूज़। वानप्रस्थाश्रमो विजयताम् इति निगदति निज समयम्, इति निगदति निज समयम्। दर्शकाः, संस्कृतविदुषां गुरूणां यदा वार्ता भवति तदा तु को नु जानीयात् संस्कृताय, संस्कृतस्य उत्कर्षाय च सदैव कर्मलग्नं केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिं प्रोफेसर श्रीनिवास वरखेड़ीवर्यम्। दर्शकाः, कार्यक्रमस्य तृतीय प्रभागे विशिष्ट संवादाय अतिथित्वेन अस्ति समामन्त्रितः प्रोफेसर श्रीनिवास वरखेड़ीवर्यः। संस्कृत समुत्थानरतेषु संस्थानेषु अनन्यस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथितं कुलपतिवर्यं श्रीनिवास वरखेड़ीवर्यं वस्तुतः अहं सादरं नौमि, स्वागतं च करोमि अत्र भवतः महोदय वार्तावल्याम्। नमस्करोमि नारायणवर्य। अचिरादेव भव्यः दिव्यः च दीक्षान्तसमारोहः केन्द्रीय संस्कृत विश्वविद्यालयस्य अनुष्ठितं गतः अस्ति। अहं ज्ञातुकामः यत् संस्कृताय वस्तुतः समर्पितः केन्द्रीय संस्कृत विश्वविद्यालयः यः, तस्य नूतनाः संस्कृतोपलब्धयः काः सन्ति इति अहं भवद्मुखादेव अत्र संस्कृतानुरागिभ्यः अहं ज्ञातुकामः। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथम दीक्षान्त समारोहोऽयम् आसीत्। 50 वर्षेभ्यः राष्ट्रीय संस्कृत संस्थानं संस्कृत क्षेत्रे संस्कृत विकासाय, शास्त्र विकासाय कार्यं करोति। परन्तु वर्षत्रयात् प्राक् केन्द्रीय संस्कृत विश्वविद्यालयत्वेन परिणमनानन्तरं काश्चन नूतन उपलब्धयः प्राप्ताः। तत्सर्वमपि प्रथमवारम् अस्माभिः प्रथम दीक्षान्त समारोहे प्रजानां सविधे, जनानां समाजे च उपस्थापितम्। अस्माकं गौरवस्य विषयः केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलाध्यक्षरूपेण प्रथम दीक्षान्त समारोहेऽस्मिन् स्वयं राष्ट्रपति महोदया आह्वानम् अंगीकृत्य समायाता। एषा एव प्रथमोपलब्धिः। विशिष्य सा संस्कृतेनैव स्वभाषणस्य आरम्भं कृतवती, संस्कृतेनैव छात्राणाम् अभिवादनं च कृतवती। संस्कृतवाक्यानि उद्धृत्य कथं राष्ट्रविकासाय, राष्ट्रनिर्माणाय संस्कृतम् अपेक्षितमित्यपि बलवत् प्रतिपादितवती। एषा प्रथमा उपलब्धिः। अस्मिन् समारोहे विशिष्य अस्माभिः आयुर्वेद विषये NCISM द्वारा
आयुर्वेद गुरुकुलानाम् आरम्भाय कश्चन संवादः विहितः। तत्फलतः अस्माकं विश्वविद्यालयस्य संबद्धतां स्वीकृत्य 25 एतादृशाः महाविद्यालयाः आरप्स्यन्ते, यत्र संस्कृतछात्राः अपि प्रवेशं प्राप्य BA-MS पदवीं प्राप्तुं शक्नुवन्ति। इदं प्राथम्येन बहुः कालात् अनन्तरम् एषा उपलब्धिः प्राप्ता। एवमेव भवतः प्रमोदाय स्यात् IKS इति यत् सर्वत्रापि इदानीं प्रसिद्धिम् आप्नोति, इंडियन नॉलेज सिस्टम, भारतविद्याः अधिकृत्य ये प्रयासाः प्रचलन्ति, केन्द्र सर्वकारस्य IKS विभागेन सह अस्माकं सम्मतिपत्रं जातं, तत्रैव समारोहे जातं, यद्द्वारा अस्माभिः संस्कृत छात्राः IIT संस्थासु, IIT छात्राः संस्कृत संस्थासु यथा शोधकार्यं कुर्वन्ति तथा एकः उपक्रमः आरब्धः। विशिष्य संस्कृत नॉलेज सिस्टम्स इत्यस्य नूतनस्य वयम् उपस्थापयितुम् इच्छामः, नूतनस्य प्रकोष्ठस्य उपस्थापयितुम् इच्छामः। IKS इत्यत्र संस्कृतमूलाः इमाः भारतविद्याः भवन्ति, अतः संस्कृतमूलविद्यारूपेण भारतविद्यानाम् उपक्रमः, भारतविद्यानाम् उपस्थापनम् अपेक्षितमिति मे भाति। अतः एतदपि अस्माभिः आरब्धमस्ति। चिरादेव अखिल भारतीय रूपक महोत्सवः जयपुर परिसरे, नाम 12 परिसरेषु अन्यतमः वर्तते जयपुर परिसरः, तत्र अनुष्ठितं गतः। अहं ज्ञातुकामः यत् रूपकादीनां, नाटकादीनां वस्तुतः माहात्म्यं तु भवति एव, नाम समाजे अपि तत् महत्त्वम् अस्माभिः दरीद्रष्टुं शक्यते, परन्तु छात्राणां दृष्ट्या कथमिव रूपकाणि तत्र उपकारकाणि भवन्ति इति, नाम तत्र वस्तुतः एतादृशम् आयोजनं यद् भवति तस्य उद्देश्यं किम् इति भवान् कृपया ज्ञापयतु। संस्कृतं केवलं शास्त्राय ज्ञानाय न भवति, अपि तु प्रयोगाय भवति। संस्कृतं भाषारूपेणापि संस्कृतं प्रयोक्तव्यं, कलारूपेणापि संस्कृतं प्रयोक्तव्यं। जयपुरे अस्माकं परिसरे बहु कालादनन्तरं प्रथमवारं रूपकमहोत्सवः अस्माभिः आचरितः। अस्मिन् रूपकमहोत्सवे अयं विशेषः आसीत्, न केवलं संस्कृतरूपकाणि अभिनीतानि, संस्कृतरूपकेषु इतरभारतीयभाषाणामपि प्रयोगः कृतः। यथा प्राचीनकाले संस्कृतप्राकृतयोः प्रयोगः क्रियते स्म, अधुना संस्कृत-हिन्दी, संस्कृत-मराठी, संस्कृत-तेलुगु, संस्कृत-कन्नड एवं रूपेण भाषाणां संस्कृतेन सह भारतीयभाषाणां प्रयोगः कृतः। तेन कारणेन नाना भारतीयभाषाभिः सह संस्कृतस्य यः सम्बन्धः सः दृढीकृतः अभूत्। जनाः अपि रुचिवन्तः आसन्, सामाजिकाः अपि एतानि रूपकाणि दृष्टवन्तः, समाजेपि प्रचारः अभूत्। अस्माकं छात्राः अपि संस्कृतनाटकानि अभिनेतुं कौशलं प्राप्तवन्तः। एवं रूपेण छात्राणां समाजस्यापि महान् उपकारकः अयं महोत्सवः आसीत् इति अहं चिन्तयामि। सत्यं। वस्तुतः नाटकादीनां रूपकाणां वा मञ्चनं न केवलं भारते अपि तु नाम विदेशेषु अपि नाम बहु प्रशंसितं भवति इति अस्माभिः ज्ञातं यत् यदा नाम भवद्विश्वविद्यालयपक्षतः लण्डन् नगरे नाटकविशेषस्य प्रस्तुतिः नाम गते एव वर्षे नाम जाता, तर्हि एतस्य नाम आयोजनस्य का योजना आसीत्, नाम कदा भवान् एवं विचारितवान् यत् तत्र अपि संस्कृतनाटकादीनां प्रस्तुतिः नाम भवत्पक्षतः स्यात् इति? किं साफल्यं च आप्तं भवता इति सर्वम् अनुभवम् अहं ज्ञातुकामः। भारतस्य अमृतवर्ष महोत्सव प्रसंगे अस्माभिः चिन्तितं विदेशेषु अपि अर्थात् भारतात् बहिरपि संस्कृतनाटकानां प्रयोगः स्यात्। तत्र संस्कृति विकास परकया संस्थया सह सम्बन्धं कृतवान्। तदानीं तत्रत्याः विशिष्य कलाविदः केचन मां एवं उक्तवन्तः यत् 25 वर्षेभ्यः लण्डन् नगरे संस्कृतनाटकानाम् अभिनयो न जातः, अतः एतस्मिन् प्रसंगे अमृतमहोत्सव प्रसंगे वयम् एतत् कर्तुं शक्नुमः इति तैः सूचना दत्ता। न केवलं लण्डन् नगरे अपि तु ऐर्लैण्ड् देशे लण्डन् नगरे
एवं इतरत्र क्वचित् एवं त्रयः प्रयोगाः अस्माकं गणेन कृताः भगवदज्जुकीय रूपकस्य विशिष्य प्रहसनस्य नाटकरचनं कृतं तत्र वस्तुतः जनाः अत्यन्तमेव वैदेशिकाः अपि सन्तुष्टाः जाताः रूपकदर्शनेन। संस्कृतस्थितेः नाम भद्रीकरणं यथा भवेत् तत् विचार्य अहं ज्ञातुकामः यत् संस्कृताय किं किं नवीनं क्रियमाणमस्ति अथ नाम संस्कृतस्य अभ्युन्नतये वस्तुतः विदेशेषु अपि परिसरादीनां व्यवस्थापनम् उद्घाटनं वा भवेत् तदर्थमपि भवता मन्ये विचारितं स्यात्। एवं संस्कृतलोकः वैश्विकः लोकः, न केवलं भारते अपि तु भारतात् बहिरपि नैके वैदेशिकाः विद्वांसः भारतीयाश्च विश्वस्तरे ये वसन्ति तेपि संस्कृतम् इच्छन्ति। तत्र अस्माकं निदर्शनं नाम यदा च अस्माकं विश्वविद्यालयस्य मुक्तस्वाध्यायपीठेन 40 पाठ्यक्रमाः उद्घोषिताः 26 राष्ट्रेभ्यः 5,000 छात्राः प्रवेशं स्वीकुर्वन्। एतदेव अस्माकं पुरस्तात् एकं निदर्शनं भवति विश्वस्तरे संस्कृतस्य विषये कथम् आदरः स्वीकृतिः वर्तते। तद्दृष्ट्या वैश्विकस्तरे ऑनलाइन न केवलम् ऑनलाइन माध्यमेन सद्यस्क माध्यमेन अपि तु साक्षादपि संस्कृतस्य शास्त्राणां च पठनपाठनेषु केन्द्रीय संस्कृत विश्वविद्यालयस्य सम्बन्धः स्यात् इति दृष्ट्या अस्मिन् वर्षे अस्माभिः नेपालदेशमारभ्य एवमेव सिंगापुर, दुबई, यूरोप, ऑस्ट्रेलिया इत्यादि खण्डेषु नाना संस्थानां माध्यमेन संस्कृत शास्त्राणां पठनपाठनार्थं सम्बन्धः स्थाप्यते। ततः अपि छात्राः इदानीं भारतम् आगच्छन्ति, विशेष्य केन्द्रीय संस्कृत विश्वविद्यालयम् आगच्छन्ति। अन्ताराष्ट्रीय योग केन्द्रं किञ्चित् आरब्धं देवप्रयागे, तत्र अपि वैदेशिकाः आगमिष्यन्ति। वयमपि इतरेषु राष्ट्रेष्वपि अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य सम्बन्धद्वारा मॉरिशस देशे अस्माभिः कृतमेव अस्ति, दुबई देशे सम्बन्धः आरब्धः, एवं अन्येषु राष्ट्रेष्वपि अस्माकं विश्वविद्यालयस्य केन्द्रोद्घाटनाय प्रयासाः विधीयन्ते। विशिष्य विकसित भारताय संस्कृतम् इति एकम् अभियानमेव स्वीकृत्य वयं प्रवृत्ताः, यत्र संस्कृतछात्राः न केवलं संस्कृतक्षेत्रे, पाठनक्षेत्रे, शोधनक्षेत्रे अपि तु इतरेष्वपि क्षेत्रेषु यथा दूरदर्शने, यथा च मनोरञ्जनक्षेत्रे, चलच्चित्रक्षेत्रे, वैद्यके, अन्यासु वृत्तिष्वपि संस्कृतछात्राः कौशलं प्राप्य कार्यं कुर्युः। संस्कृतस्य प्रभावः सर्वत्र भवेदित्येव आशया अस्माभिः नाना कार्यक्रमाः क्रियन्ते। विशिष्य विधिविषयेपि अस्माभिः अस्मिन् वर्षे LLB कार्यक्रमः संस्कृतछात्राणां कृते आरप्स्यते। अर्थात् केन्द्रीय संस्कृत विश्वविद्यालयः केवलं संस्कृत मात्रं न पाठयति, अपि तु बहुशेक विश्वविद्यालय रूपेण संस्कृत माध्यमेन संस्कृत मूलग्रन्थेषु विद्यमानान् विषयान् अन्य क्षेत्रेषु अपि प्रसारयितुं शिक्षा कार्यक्रमान् सम्पादयति इति अयं विशेषः। अस्तु महोदय, भवादृशानां कुलपतिवर्याणां विचारान् ज्ञायं ध्यायं च मन्ये अस्मदीयदर्शकाः उपकृताः भवेयुः। तेपि संस्कृतक्षेत्रे अधिकाधिक प्रवेशार्थं नाम प्रेरिताः भवेयुः इति अहं नाम उद्भावयामि। तावत् भवता अस्मदर्थं वार्तावल्यर्थं समयः अभिकल्पितः, तदर्थम् अहं वार्तावलीपक्षतः अत्र भवते बहुशः धन्यवादान् ज्ञापयामि। नमो नमः। वार्तावल्याः भवतां सर्वेषां कृते वीक्षकाणां कृते मम धन्यवादाः। वार्तावलीद्वारा संस्कृतस्य सुगन्धः गृहं गृहं प्रविशति इति महते प्रमोदाय धन्यवादः। अनुगृहीतः स्मः। नूनं हि संस्कृतं प्रति गुरुवर्यस्य विचारान् श्रुत्वा अस्माभिः सह दर्शकाः अपि लाभान्विताः भवेयुः। तथैव अस्तु। अधुना संस्कृतेन सम्बद्धं संगीतशास्त्रं स्मरामि। अहो अवगतं, न तु संगीतशास्त्रं परं संस्कृतसङ्गीतनिर्झरीं स्मरति। सम्यक् अवगतम्। तर्हि अविलम्बं प्रस्तुमः मनोहरं सुमधुरं कर्णप्रियं च प्रभागं संगीतनिर्झरीम् इति। या सृष्टिः स्रष्टुराज्ञा
वहति विधिभूतं या वीर्याच्च होत्री। ये द्वैकालं विदग्धाः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वम् यामाहुः सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्ना तनुभिरवतु ताभिरष्टाभिरीशः। संगीते एव निमग्नाः निरीक्षकाः अद्यतने कार्यक्रमे अत्रैव विरामं संघोषयामः। आगामिनम् अङ्कं प्रस्तोतुं नवं च समानेतुं भवतां प्रतिक्रियाः निवेदयामः। अतः अधोलिखिते सन्देशे स्वीय प्रतिक्रियाः अवश्यं प्रेषयन्तु भवन्तः। तावत् कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नमस्कारः।